श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 86 साल्वादिवधः भारतयुद्धं च। साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानं विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पुरीम् अभ्यभाङ्क्षीत्। प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैः न्यग्रहीद् उग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः। तावत् त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्धाः स च किल गदया शार्ङ्गमभ्रंशयत्ते। मायातातं व्यहिंसीत् अपि तव पुरतः तत्त्वयापि क्षणार्धं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीत्। क्षिप्त्वा सौभं गदाचूर्णितमुदगनिधौ मङ्क्षुसाल्वेऽपि चक्रेणोत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्जत् गदां ते। कौमोदक्या हतोऽसौ अपि सुकृतनिधिः चैद्यवत् प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः। त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृथाः चेलमालाम् अनन्ताम्। अन्नान्तप्राप्त शर्वांशजमुनिचकितद्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन् मुनिगणमकृथाः तृप्तिमन्तं वनान्ते। युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्थं। भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः। जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयाळुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा। को वध्यः कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपम्। भक्तोत्तं सेथ भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत्ययुतसमधिकं प्राप्तसादे च पार्थे। निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमधो वीक्ष्य मोदादपागाः। युद्धे द्रोणस्य हस्तिस्थिररण भगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्त चक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजम्। नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव नहि भवान् पाण्डवानाम् अकार्षीत्। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूतक्षयकृत् अथ सुतं तत्पदे कल्पयित्वा। यज्ञघ्नं वल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते। सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते। संसुप्तद्रौपदेयक्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे। उच्छित्यै पाण्डवानां पुनरपि च विशत्युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वम्। धर्मौघं धर्मसूनोः अभिदधत् अखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयम्। संयाज्याथाश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।